సౌందర్యలహరి 11 నుండి 20 వరకు. శ్రీమాత్రే నమః. చతుర్భిः శ్రీకంఠైः శివయువతిభిः పంచభిరపి ప్రభిన్నాభిः శంభోర్నవభిరపి మూలప్రకృతిభిः చతుశ్చత్వారింశద్ వసుదళకళాశ్రుత్రివలయ త్రిరేకాభిः సార్ధం తవ శరణకోణాः పరిణతాः. त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः. यदा लोकौत्सुक्या दमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिश सायुज्य पदवीं. नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः. गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात्कृट्यत्काञ्च्यो विगलितदुकूला युवतयः. क्षितौ 56 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि दिष्षट्त्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगं शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणस्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः फणितयः. कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी. सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः. सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः. तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमनिमग्नां स्मरति यः. भवन्त्यस्यत्रस्यद् वनहरिणिशालीननयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः. मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषि ते मन्मथकलां. स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां. किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः. स सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया. శ్రీమాత్రే నమః. ఇలాగే 10 శ్లోకాలు చొప్పున ఆడియో పెట్టడం జరుగుతుంది. అందరూ చక్కగా ప్రాక్టీస్ చేసుకోండి. మరి అలాగే మీకు నచ్చినట్లయితే ఒక లైక్ ఇవ్వడం మర్చిపోకండి. ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోస్ అన్నీ కూడా ఈ యూట్యూబ్లోనే వస్తాయి, మీకు గ్రూప్స్లోకి రావు. జై శ్రీమన్నారాయణ.